शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्तेः स्तोत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसार संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभ विष्णवे ॐ नमो विष्णवे प्रभ विष्णवे श्रीवैशम्पाय न उवाच श्रुत्वा धर्मा शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकम् दैवतम् लोके किम् वाप्येकम् परायणम् स्तुवन्तः कङ्कमत्यन्त प्राप्नुयुर्मान शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किम् जपन्मुच्यते जन्तुर्जन्म संसार बन्धनात् श्रीभीष्म उवाच जगत् देवदेव देवदेववनन्तम् पुरुषोत्तमम् स्तुवन् नाम सहस्रेण पुरुषः स तमेव नित्यम् भक्त्या पुरुषमव्ययम् ध्यायम् स्तुवन् नमस्यञ्चयजमानस्तमेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षम् भवेत् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूत भवोद्भवम् एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् स्तवैरच्चेन्नरः सदा परमम् यो महत्तेजः परमम् यो महत्तपः परमम् यो महद्ब्रह्म परमं यः परायणम् पवित्राणाम् पवित्रम् यो मङ्गलानाम् च मङ्गलम् द्रैवतम् देवतानाम् च भूता भूतानाम् यो व्ययप्रिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रणयन् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पाप यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नाम् सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकी सुतः अमृताम् शुद्भवो ब्रीजम् शक्तिर्देव नन्दनः तृसामाहृदयम् तस्य शान्त्यर्थे विनियुज्यते विष्णुम् जिष्णुम् महाविष्णुम् प्रभु विष्णुम् महेश्वरम् अनेकरूप दैत्यान्तम् नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुच्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता शुद्भवो भानुरिति बीजम् देवकी नन्दन श्रेष्ठेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्ख बृन्नन्दकी चक्रीति कीलकम् शाङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामरः सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शन काल इति लिग्बन्धः श्री इति ध्यानम् श्रीमहाविष्णु प्रीत्यर्थे जपे विनियोगः ध्यानम् क्षियोद प्रदेशे विलसत् सैकते मौक्तिकानाम् माला निभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्त पीयूष आनन्दीन पुनीयादरि नरिन गदा शङ्ख पाणिर्मुकुन्दः भूःपादौ यस्य नाभिर्वीर सूर्यौ च नेत्रे कर्णावाशाशिरो द्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थम् यस्य विश्वम् सुर भोगि गन्धर्व दैत्यैः चित्रं रं रम्यते तं त्रिभुवन वपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजग शयनं पद्मनाभं सुरेश विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमल नयनं योगि हृद्या गम्यम् वन्दे विष्णुं भव भयहरं सर्वलोकैकनाथम् मेघश्यामम् पीत कौशेय वासम् श्रीवत्साङ्कम् कौस्तुभोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकाय विष्णुम् वन्दे सर्वलोकैकनाथम् नमः भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे, विष्णवे स स सहार वक्षस्थल शोभि नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेम सिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत् साङ्कित वक्षसम् रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये विश्वम् विष्णुर्वशत्कारो भूतभव्यभवत्प्रभुः भूतगृग्भूतमृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानाम् परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम् नेता प्रधान पुरुषेश्वरः नारसिंहव पुश्रीमान् केशवः पुरुषोत्तमः सर्वः शर्व शिवस्थानुर्भूतादिर्निधिर व्ययः सम्भवो भव नो प्रभव प्रभुरीश्वरः स्वयम्भूष्यम्बुरादित्य पुष्कराक्षोमः स्वनः अनादिनि धनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषि केश विश्वकर्मा मनुस्पष्टास्थविष्ठस्थविरोध्रुवः अग्राह्यै शाश्वत कृष्णो लोहिताक्षप्रदर्दनः प्रभुतस्त्रिक कुब्धाम पवित्रम् मङ्गलम् परम् ईशान प्राणदप्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष्य कृतज्ञकृतिरात्मवान् सुरेशः शरणम् शर्म विश्वरेत अधः संवत्सरो सर्वदर्शनः अजः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोग विनिसृतः वसुर्वसुमनः सत्यः समात्मा समः अमोघः पुण्डरी काक्षो वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयो निःशुचिश्रमाः अमृत शाश्वतस्थाणुर्वरालोहो महतपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेद विदव्यङ्गो वेदाङ्गो वेद वित् ध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्टश्चतुर्भुजः भ्राजिष्णुर्भो भोक्ता सहिष्णुर्जगदादिजः द्विजः अनघो विजयो जेता विश्वयो निः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः सुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः द्युतिः अनिर्देश्य वपुश्रीमानमे आत्मा महादृधृद् महे मही भर्ता श्रीनिवासः सतङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदम्पतिः मरिचिद्धमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सु तपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धि स्थिरः अजो दुर्मर्षण शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिष स्रग्ीवाचस्पतिरुदारधीः अग्रणी द्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्र पात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अधः संवत्तको भङ्गिरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधृक् विश्व सत्कर्ता सत्कृतः साधुर्जन्धुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्ट शिष्ट सिद्धार्थ सिद्ध सङ्कल्पः सिद्धिदस्सिद्धि साधनः वृषा हि वृषभो विष्णुर्वृषपर्व वृषोदरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपशिपिमिष्ट प्रकाशनः ओजस्तेजोऽ प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्कर द्युतिः अमृतां शुद्भवो भानुः शश बिन्धुः सुरेश्वरः औषधम् जगदः सेतुः सत्यधर्म पराक्रमः भूतभव्य भवन्नाथ पवन पावनो नलः कामः काम कृत्कान्तः कामः कामप्रद प्रभुः युगादिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी न वृषः क्रोधः क्रोध विश्वबाहुर्महीधरः अच्युत प्रथितः प्राण प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्द स्कन्द धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुराजिदेवः पुरन्दरः अशोकस्तारणस्तार शूर शौरिर्जनेश्वरः अनुकूलश्च तावर्तः पद्मी पद्मनि भेक्षणः पद्मगर्भः शरीरभृद् महर्धिर्वृद्धो वृद्धात्मा महाक्षोगरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभावो वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भ परमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परधिक् परमस्पष्टस्तुष्ट पुष्टः शुभे क्षणः रामो विरामो विरतो मार्गो नेयो नेयोनयोनयः ने वीरः शक्तिमताम् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राणप्राणद प्रणव पृतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शन परमेष्ठी परिग्रहः उग्रत् संवत्सरो दक्षो विश्रामो विश्व दक्षिणः बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थ भूर्धर्मयूपो भूर्धर्म यूपो महामघः नक्षत्रनेमिर्नक्षत्रे क्षमः क्षामः समीहनः यज्ञयिज्ञो मेद्यश्च क्रतुः सत्रं सदाङ्गदिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतस् सुखः सूक्ष्म सुघोषः सुखरस्सु हृदि मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापन स्ववशो व्यापी नैत्र आत्मा कर्म हृदि वत्सरो वत्सरो वत्सी रोधरेश्वरः धर्म कुब्धर्मीक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिलेमिः सत्तस्तसिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देव उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपिन्द्रो